अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसाम् अनपेक्ष्य च पौरुषम्। मोहात् आरभ्यते कर्म यत् तत् तामसम् उच्यते। अनुबन्धं क्षयं हिंसाम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् अनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म मोहादारभ्यते कर्म यत्तत्तामसमुच्यते यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम् अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते।